ओम प्रचंडायै नमः आह्वयामि स्थापयामि ओम दंड विक्रमायै नमः आह्वयामि स्थापयामि ओम सुसुग्न्यै नमः आह्वयामि स्थापयामि ओम पापहन्त्र्यै नमः आह्वयामि स्थापयामि ओम काल्यै नमः आह्वयामि स्थापयामि ओम रुधिरपायिन्यै नमः आह्वयामि स्थापयामि ओम वसाधयायै नमः आह्वयामि स्थापयामि ओम गर्भवक्षायै नमः आह्वयामि स्थापयामि ओम सबहस्तायै नमः आह्वयामि स्थापयामि ओम आंत्रमालिन्यै नमः आह्वयामि स्थापयामि ओम स्थूलकेश्यै नमः आह्वयामि स्थापयामि ओम बृहत्कुक्ष्यै नमः आह्वयामि स्थापयामि ओम सर्पास्यायै नमः आह्वयामि स्थापयामि ओम प्रेतवाहनायै नमः आह्वयामि स्थापयामि ओम दंडसूकाकरायै नमः आह्वयामि स्थापयामि ओम क्रोंच्यै नमः आह्वयामि ओम स्थापयामि मृगशीर्षायै नमः आह्वयामि स्थापयामि ओम वृषाननायै नमः आह्वयामि ओम स्थापयामि व्यात्तास्यायै नमः आह्वयामि स्थापयामि ओम धूमनिश्वासायै नमः आह्वयामि स्थापयामि ओम व्योमेकचरणोद्दशै नमः आह्वयामि स्थापयामि ओम दापिन्यै नमः आह्वयामि स्थापयामि ओम शोषणिदृष्ट्यै नमः आह्वयामि स्थापयामि ओम कौटर्यै नमः आह्वयामि स्थापयामि ओम स्थूलनासिकायै नमः आह्वयामि स्थापयामि ओम विद्युत्प्रभायै नमः आह्वयामि स्थापयामि ओम बलाकास्यायै नमः आह्वयामि स्थापयामि ओम मार्जार्यै नमः आह्वयामि स्थापयामि ओम घटपुतनायै नमः आह्वयामि स्थापयामि ओम अट्टाटहासायै नमः आह्वयामि स्थापयामि ओम कामाक्ष्यै नमः आह्वयामि स्थापयामि ओम मृगाक्ष्यै नमः आह्वयामि स्थापयामि ओम मृगलोचनायै नमः। थोड़ा पुष्पनी पाकड़ी हाथ में राखिए। ओम मनो ज्योतिर्जगतामाज्यस्य बृहस्पतिर्जगनामि महन्तानो द्वारिष्ठान् जगनगो स्वामी महन्दधातो कामो प्रतिष्ठा। ओम भूर्भुवस्सु महाकाली आदि गजाननादि चतुष्षष्टि योगिनी मंडल देवताभ्यो नमः। सुप्रतिष्ठिता वरदा भवता इदमत्र चंदनाक्षत पुष्पाणि समर्पयामि। जलनी आचमनी भरी राखिए। एतानि अत्र धूप दीप नैवेद्य मुखवास फलतांबूल हिरण्य दक्षिणां वस्त्र सौभाग्य अलंकारादि समर्पयामि स्थाने अर्पयामि। अथ प्रार्थयेत ત્યાંથી બીજા નંબરનું સ્થાપન યોગીની માતાજીનું અહીંયા હાથ જોડી બેઠા બેઠા પ્રાર્થના કરીએ। જય ભગવતી દેવી નમો વરદે જય પાપ વિનાશિની बहुफल दे। जय भगवती देवी नमो वरदे जय पाप विनाशिनी बहुफल दे। जय सोमबनि सोमबक पान धरे जय सोमबनि सोमबक पाल धरे। प्रणमामि तु देवी नरार्ति हरे प्रणमामि तु देवी नरार्ति हरे प्रणमामि तु देवी नरार्ति हरे प्रणमामि तु देवी नरार्ति हरे। चतुष्षष्टि योगिनी मंडल देवताभ्यो नमः प्रार्थना पूर्वकम नमस्कारान् समर्पयामि। आत्मनि वरे राख्यो अनेन अक्षते आवाहन पूजन प्रतिष्ठापना केन कर्मणा योगिनी मंडल देवता प्रियन्ता नमः। क्षेत्रपालस्य पूजनम। આ ખૂણા વાયવ્ય ખૂણાની અંદર જે સ્થાપન કર્યું 51 ક્ષેત્રપાલ દેવતાનું છે। હર હંમેશને માટે દરેક દિશામાંથી આપણું આપણા પરિવારનું આપણા ગામનું રક્ષા કરે અને સર્વત્ર આપણે વિજય અપાવે એટલા માટે 51 ક્ષેત્રપાલ ભગવાનની પૂજા છે। ડાબા હાથની અંદર ચોખા રાખો અને ફરી વખત દેવતાઓનું આવાહન કરતા જઈએ।
ओम न ईश्वासमा विदन्यन्यमस्माद वैश्वानरात् पूरयेतारमग्ने नमवृधन्नमृता अमर्त्यं वैश्वानरं चैत्रजित्याय देवाः ओम क्षेत्रजित्याय देवताभ्यो नमः ચાલો ચોખા મુકતા જઈએ ઓમ અજરાય નમઃ अवयामि धापयामि બીજા ઓમ વ્યાપકાય નમઃ अवयामि धापयामि ઓમ ઇન્દ્ર ચોરાય નમઃ अवयामि धापयामि ઓમ ઇન્દ્ર મૂર્તયે નમઃ अवयामि धापयामि ओम मोक्षाय नमः अवयामि धापयामि ओम कुष्माण्डाय नमः अवयामि धापयामि ओम वरुणाय नमः अवयामि धापयामि ओम बटुकाय नमः अवयामि धापयामि ओम विमुक्ताय नमः अवयामि धापयामि ओम लिप्तकायाय नमः अवयामि धापयामि ओम लीलाकाय नमः अवयामि धापयामि ओम एकदृष्टाय नमः अवयामि धापयामि ओम ऐरावताय नमः अवयामि धापयामि ओम औषधिद्राय नमः अवयामि धापयामि ओम बंधनाय नमः अवयामि धापयामि ओम दिव्यकाय नमः अवयामि धापयामि ओम कंबलाय नमः अवयामि धापयामि ओम भीषणाय नमः अवयामि धापयामि ओम गव्याय नमः अवयामि धापयामि ओम घंटाय नमः अवयामि धापयामि ओम व्यालाय नमः अवयामि धापयामि ओम अणवे नमः अवयामि धापयामि ओम चंद्रवारुणाय नमः अवयामि धापयामि ओम फटाटोपाय नमः अवयामि धापयामि ओम जटालाय नमः अवयामि धापयामि ओम क्रतवे नमः अवयामि धापयामि ओम घंटेश्वराय नमः अवयामि धापयामि ओम विटंकाय नमः अवयामि धापयामि ओम मणिमानाय नमः अवयामि धापयामि ओम गणबंधवे नमः अवयामि धापयामि ओम डामराय नमः अवयामि धापयामि ओम ढुंडीकरणाय नमः अवयामि धापयामि ओम स्थविराय नमः अवयामि धापयामि ओम दंतुराय नमः अवयामि धापयामि ओम धनदाय नमः अवयामि धापयामि ओम नागकर्णाय नमः अवयामि धापयामि ओम महाबलाय नमः अवयामि धापयामि ओम थेतकाराय नमः अवयामि धापयामि ओम चिक्कराय नमः अवयामि धापयामि ओम सिंहाय नमः अवयामि धापयामि ओम मृगाय नमः अवयामि धापयामि ओम यक्षाय नमः अवयामि धापयामि ओम मेघवाहनाय नमः अवयामि धापयामि ओम तीक्ष्णोष्ठाय नमः अवयामि धापयामि ओम अनलाय नमः अवयामि धापयामि ओम शुक्लतुंडाय नमः अवयामि धापयामि ओम सुधालापाय नमः अवयामि धापयामि ओम बर्बरकाय नमः अवयामि धापयामि ओम पवनाय नमः अवयामि धापयामि ओम पावनाय नमः अवयामि स्थापयामि मनोज्योतिर्जगदामाज सब्रजपतिर् जग्नामि मन्दानो द्वारिष्ठं जग्नगो समिमं दधातु देवासह्यमादयन्तामो प्रतिष्ठा ओम भूर्भुवः स्वः एकपञ्चाशदराजि क्षेत्रपाल मंडल देवताभ्यो नमः पुष्पपद्राव्य सुप्रतिष्ठिता वरदा भवता इदमत्र चंदनाक्षत पुष्पाणिं समर्पयामि जलनी आत्मनि भरे અને ઓમ એતાન્યત્ર ધૂપ દીપ ગંધ પુષ્પ નૈવેદ્ય મુખવાસ ફલતાંબૂલ હિરણ્ય ગર્ભ દક્ષિણામ સમર્પયામિ પરિકલ્પયામિ વા ભાવયામિ એક ચિત્તે હાથ જોડી ક્ષેત્રવાલ ભગવાનની પ્રાર્થના કરી જાય यं यं यक्षरूपदशदिशनो वदनं भूमिकम्पायमानं सं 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 संहारमूर्ति शिरमुकुट जटाजूट चंद्रबिंबम દમ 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 દીર્ઘ કેસમ વિકૃત નખમુખમ ऊर्ध्वरेखां कपालं पं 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 पापनाशं प्रणत पशुपति भैरवं क्षेत्रपालम् एक 50 क्षेत्रपाल मंडल देवता भीरमा बेठा बेठा पगे लागी नमस्कारान् समर्पयामि तत सर्वतो भद्र मंडल देवता नाम पूजनम ત્યાં વચ્ચે મુખ્ય જે સ્થાપન છે વચ્ચે મંડળ બનાવવામાં આવ્યું છે જેને 356 દેવતા એની અંદર પધરાવાના છે ત્યાં ભદ્ર મંડળના દેવતાઓની પૂજા કરવાની ફરી વખત ડાબા હાથમાં ચોખા રાખી જાઓ બ્રહ્માજી એમનો પરિવાર વિષ્ણુ પરમાત્મા એમનો પરિવાર ભગવાન શિવજી ભોળાનાથ એમનો પરિવાર હિન્દુસ્તાનની અંદર જેટલી શક્તિપીઠ છે જેટલા સમુદ્ર છે જેટલા ઋષિ છે દરેકનું આવાહન છે ओम भूर्भुवः स्वः ब्रह्मणे नमः अवयामि धापयामि ओम सोमाय नमः अवयामि धापयामि ओम ईशानाय नमः अवयामि धापयामि ओम इंद्राय नमः अवयामि धापयामि ओम अग्नये नमः अवयामि धापयामि ओम यमाय नमः अवयामि धापयामि ओम नैऋतये नमः अवयामि धापयामि ओम वरुणाय नमः अवयामि धापयामि ओम वायवे नमः अवयामि ओम धापयामि अष्टवसुभ्यो नमः अवयामि ओम धापयामि एकादश रुद्रेभ्यो नमः अवयामि ओम धापयामि द्वादशादित्येभ्यो नमः अवयामि धापयामि ओम अश्वेभ्यां नमः अवयामि धापयामि
ओम सपैतृक विश्वेभ्यो देवेभ्यो नमः आवायामि स्थापयामि ओम सप्तयक्षेभ्यो नमः आवायामि स्थापयामि ओम भूतनागेभ्यो नमः आवायामि ओम स्थापयामि गंधर्वाप्सरोभ्यो नमः आवायामि स्थापयामि ओम स्कंदाय नमः आवायामि ओम स्थापयामि नंदीश्वराय नमः आवायामि ओम स्थापयामि शूलमहाकालाभ्यां नमः आवायामि ओम स्थापयामि दक्षादि शब्दगणेभ्यो नमः आवायामि ओम स्थापयामि भगवती दुर्गायै नमः आवायामि ओम स्थापयामि विष्णवे नमः आवायामि ओम स्थापयामि स्वधा सहित पितृभ्यो नमः आवायामि स्थापयामि मृत्युरोगाभ्यां नमः आवायामि स्थापयामि ओम श्री गणपतये नमः आवायामि स्थापयामि ओम मदभ्यो नमः आवायामि ओम स्थापयामि मरुद्भ्यो नमः आवायामि स्थापयामि ओम पृथिव्यै नमः आवायामि ओम स्थापयामि गंगादि नदीभ्यो नमः आवायामि स्थापयामि ओम सप्तसागरेभ्यो नमः आवायामि स्थापयामि ओम मेरवे नमः आवायामि स्थापयामि ओम गदायै नमः आवायामि स्थापयामि ओम त्रिशूलाय नमः आवायामि स्थापयामि ओम वज्राय नमः आवायामि स्थापयामि ओम शक्तये नमः आवायामि स्थापयामि ओम दंडाय नमः आवायामि स्थापयामि ओम खड्गाय नमः आवायामि स्थापयामि ओम पासाय नमः आवायामि स्थापयामि ओम अंकुशाय नमः आवायामि स्थापयामि ओम गौतमाय नमः आवायामि ओम स्थापयामि भरद्वाजाय नमः आवायामि ओम स्थापयामि विश्वामित्राय नमः आवायामि स्थापयामि ओम कश्यपाय नमः आवायामि स्थापयामि ओम जमदग्नये नमः आवायामि स्थापयामि ओम वसिष्ठाय नमः आवायामि स्थापयामि ओम अत्रये नमः आवायामि स्थापयामि ओम अरुन्धत्यै नमः आवायामि स्थापयामि ओम इन्द्रियै नमः आवायामि स्थापयामि ओम कौमार्यै नमः आवायामि स्थापयामि ओम ब्राह्म्यै नमः आवायामि स्थापयामि ओम वाराह्यै नमः आवायामि स्थापयामि ओम चामुण्डायै नमः आवायामि ओम स्थापयामि वैष्णव्यै नमः आवायामि स्थापयामि ओम माहेश्वर्यै नमः आवायामि ओम स्थापयामि वैनायक्यै नमः आवायामि स्थापयामि ओम वेरावडी देवीयै नमः आवायामि स्थापयामि जमनाथनी अंदर थोड़ा पुष्पो राखे मनो ज्योतिर्जुगतामाज्यस्य बृहद्भद्र जगनमे मंतनो त्वरिष्ठं जगनगो समे मंदधातो देवासैहमादयन्तामो प्रतिष्ठा भगवती माँ भेरावड़ी सहित ब्रह्माद्यावाय सर्वतो भद्रमंडल देवताभ्यो नमः सुप्रतिष्ठिता वरदा भवता इदमत्र चंदनाक्षत पुष्पाणिं समर्पयामि जलमादाय जलनि आत्मनि भर्ये एतानि अत्र धूप दीप गंध पुष्प नैवेद्य मुखवास फलतांबूल हिरण्यगर्भ दक्षिणां वस्त्रादिकं सौभाग्य अलंकारादि अनेकं समर्पयामि परिकल्पयामि भावयामि हाथ जोड़ी વેરાવળી માં સહિત સર્વતો ભદ્રમંડળના દેવતાઓને પ્રાર્થના કરો. બાલરવે દ્યોતે મેંદો કેરેટા તોંગ કુચામ નયનાત્રયુક્તામ સ્મેર મુખે વર દાંકુશ પાસા દાંકુશ પાસા ભીતે કરા પ્રભજે ભુવનેશી ભીતે કરા પ્રભજે ભુવનેશી સ્વા ભગવતે શ્રી વીરાવળી દેવી પ્રમુખ સર્વતો ભદ્રમંડળ દેવતાભ્યો નમઃ પ્રાર્થના પૂર્વક નમસ્કારાં સમર્પયામિ ચમચી ભરી રાખજો અને ના કૃત પૂજનેના સર્વતો ભદ્રમંડળ દેવતા સંગા સપરિવારા પ્રિયના અત પીઠ દેવતાનાં પૂજનમ ત્યાં ખૂણાની અંદર આપણે કલશ પધરાવ્યા ત્યાં એક સ્થાપન કરેલું છે ભગવાન શિવજીનું સ્થાપન છે રુદ્રના દેવતાઓ પીઠના દેવતાઓ એમનું આપણે આવાહન કરી જઈએ ડાબા હાથની અંદર ચોખા રાખજો રુદ્રના દેવતાઓ એમનું આવાહન છે ચાલો હરિ ઓમ આધાર શક્તિય નમઃ आवायामि स्थापयामि ચાલો બે દાણા મુકતા જઈએ ઓમ કુરુમાય નમઃ आवायामि स्थापयामि ઓમ અનંતાય નમઃ आवायामि स्थापयामि ઓમ વરાહાય નમઃ आवायामि स्थापयामि ઓમ પૃથિવ્યય નમઃ आवायामि स्थापयामि ओम विचित्र दिव्य रत्न मंडपाय नमः आवायामि स्थापयामि ओम कल्प वृक्षेभ्यो नमः आवायामि स्थापयामि ओम सुवर्ण वेदिकाय नमः आवायामि स्थापयामि ओम रत्न सिंहासनाय नमः आवायामि स्थापयामि ओम धर्माय नमः
आह्वयामि स्थापयामि ज्ञानाय नमः आह्वयामि स्थापयामि वैराग्याय नमः आह्वयामि स्थापयामि ऐश्वर्याय नमः आह्वयामि स्थापयामि धर्माय नमः आह्वयामि स्थापयामि ज्ञानाय नमः आह्वयामि स्थापयामि वैराग्याय नमः आह्वयामि स्थापयामि अनैश्वर्याय नमः आह्वयामि स्थापयामि कल्पाकाराय अनन्ताय नमः आह्वयामि स्थापयामि ओम पद्माय नमः आह्वयामि स्थापयामि ओम आनन्दकन्दाय नमः आह्वयामि स्थापयामि ओम संविन्नालायाय नमः आह्वयामि स्थापयामि ओम प्रकृतिमय पत्रेभ्यो नमः आह्वयामि स्थापयामि ओम विकारमय केसरेभ्यो नमः आह्वयामि स्थापयामि ओम पंचाशतवर्ण बीजाढ्यकर्णिकायै नमः आह्वयामि स्थापयामि ओम संसत्वाय नमः आह्वयामि स्थापयामि ओम ब्रह्म रजसे नमः आह्वयामि स्थापयामि ओम तम तमसे नमः आह्वयामि स्थापयामि ओम सूर्यमण्डलाय नमः आह्वयामि स्थापयामि ओम सोममण्डलाय नमः आह्वयामि स्थापयामि ओम वह्निमण्डलाय नमः आह्वयामि स्थापयामि ओम ब्रह्मणे नमः आह्वयामि स्थापयामि ओम विष्णवे नमः आह्वयामि स्थापयामि ओम मम महेश्वराय नमः आह्वयामि स्थापयामि ओम आत्मने नमः आह्वयामि स्थापयामि ओम अंतरात्मने नमः आह्वयामि स्थापयामि ओम परमात्मने नमः आह्वयामि स्थापयामि ओम ज्ञानात्मने नमः आह्वयामि स्थापयामि ओम वामायै नमः आह्वयामि स्थापयामि ओम ज्येष्ठायै नमः आह्वयामि स्थापयामि ओम रौद्र्यै नमः आह्वयामि स्थापयामि ओम काल्यै नमः आह्वयामि स्थापयामि ओम कलविकर्णीयै नमः आह्वयामि स्थापयामि ओम बलविकर्णीयै नमः आह्वयामि स्थापयामि ओम बलप्रमथिन्यै नमः आह्वयामि स्थापयामि ओम सर्वभूतदमन्यै नमः आह्वयामि स्थापयामि ओम मनोन्मन्यै नमः आह्वयामि स्थापयामि ओम नमो भगवते सकलगुणात्मशक्तियुताय अनन्ताय योगपीठात्मने नमः आह्वयामि स्थापयामि ज्योतिर्जोगदामाज्यस्य बृहस्पतिर्जग्नामि मन्तानो वरिष्ठं जग्नग्नो समीमं दधातु देवासह्यमादयन्तामो प्रतिष्ठा लिंगदो रुद्रभटलदेवताभ्यो नमासु प्रतिष्ठिता वरदा भवत इदमत्र चंदनाक्षत पुष्पाणिं समर्पयामि भाइयों છે જલની આચમની ભરી રાખજો एतानि अत्र धूप दीप गंध पुष्प नैवेद्य मुखवास फलतांबूल हिरण्यगर्भदत्तं दक्षिणां समर्पयामि परिकल्पयामि भावयामि। हाथ जोड़ी भगवान रुद्રની प्रार्थना કરીએ ભાઈ બેઠા બેઠા ભગવાન શિવજીનું સ્મરણ કરજો। जय शंकर पार्वती पते मृड शंभो शशिकांड मंडना मदनान्तक भक्त वत्सल प्रिय कैलास सदया सुधामुदे श्री रुद्रमंडल देवताभ्यो नमः प्रार्थना पूर्वक नमस्कार समर्पयामि। आत्मनि परिराज्यो ओम मानेना रुद्रमंडल देवता नाम अक्षरे आवान पूजन प्रतिष्ठापना खेन कर्मणा रुद्रमंडल देवता संगा सपरिवार प्रियता पदाग्नि स्थापनम ब्रह्मा पूजनम। હાથની અંદર પુષ્પની પાખડી રાખી હાલો ભાઈ આજે છે ને અગ્નિ પધરાવવાનું છે અગ્નિચક્ર પણ આજે રહેલું છે મુખ્ય કુંડમાં અગ્નિ આજે પધરાવવાનું છે પંચભૂત સંસ્કાર
ઓમ કર્મ દર્ભે પરિસમૂયા યા પરિસમૂયા પરિસમૂયા તાંડરભા નિશાને નિક્ષેપ્ય શ્રુવમૂલેનઃ ઓમ ગોમયોદકાભ્યામ ઉપલેપ્ય ઉપલેપ્યા ઉપલેપ્યા અનામિકાંગુષ્ઠાભ્યામ ઉદ્ધૃત્યા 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 મૂલેનાથી શ્લોરેકા યા ઉલ્લેખ્યા ઉલ્લેખ્યા રાજા પ્રત્યદેશેના શુદ્ધ જલેના અભ્યોક્ષ્યા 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 અગ્નિમુખ સમાદાય આયા બોલીએ શ્રી યજ્ઞ નારાયણ ભગવાન કે જય. બોલીએ શ્રી વેરાવળે માત કે જય. અગ્નિમ પ્રજ્વલિતમ વંદે જાતવેદો ઉદાસનઃ હિરણ્યાભરણમમલં સમૃદ્ધો વિશ્વતો મુખા ઓમ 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 इति पंचदश प्रणव ओमकार पूर्वक अग्नि स्थापनम भो अग्ने त्वम् आवाहितो भव भो अग्ने त्वम् स्थापितो भव भो अग्ने त्वम् सन्नितो भव भो अग्ने त्वं सन्निरुद्धो भव भो अग्ने त्वं सरंगेन सकले कृतो भव भो अग्ने त्वम् अमृते कृतो भव भो अग्ने त्वं परमे कृतो भव भो अग्ने त्वं प्रार्थितो भव एक बिलीपत्रम एक पुष्पम एक लोटा जल की धार दयालु रिज के देत है चंद्र मोरी फल जार वागांबरम भस्माभरम जटाजूत निवास आसन जमाए बैठे हैं कृपा सिंधु कैलाश कैलाश के निवासी कैलाश के निवासी नमु बार बार हूँ आयो चरण तिहारे प्रभु पार तार हूँ आयो चरण तिहारे प्रभु पार तार हूँ भक्तों को कभी तुमने शिव निराश ना किया मांगा भी ने जो चाहा वरदान दे दिया यज्ञेस्मिन् ब्रह्मा भव श्रीफलोत्तमः ओम ब्रह्म देवताभ्यो नमः नमस्कारान् समर्पयामि अथ नवग्रह मंडल देवतानां भोजनम नवग्रह स्थापन पूजनं च ચાલો ફરી વખત ડાબા હાથની અંદર ચોખા રાખીએ ભાઈ. સમંત્ર નવગ્રહ દેવતાનું સ્થાપન પૂજન આવશે. 45 દેવતા એમનો પરિવાર. એક એક મંત્ર પૂરો થાય આવાહ્યામી સ્થાપ્યામી આવે ત્યારે જ ચોખા મૂકવાના છે. મંત્ર જ્યારે અહીંથી બોલાતા હોય ત્યારે તમારે કાન દ્વારા શ્રવણ કરવાના છે. હરિ ઓમ આકૃષ્ણેન રજસા વર્તમાનો નિવેશયન્નમૃતં મર્ત્યં ચ हिरण्येन सवितारथेन देवो जाति भुवनानि पश्यन्ना ओम भूर्भुवस्व सूर्याय नमः श्रियम् आह्वयामि स्थापयामि इमं देवा असपदनग्नो सुवध्वं
महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रसेन्द्रियाय मामुख्या बुधरामुखे बुधरामसे विषये खावो मीराजा सोमोऽस्माकं ब्रह्मणा नागुराजा ओम भूर्भुवः स्वः चंद्रमसे नमः चन्द्रमसमाह्यामि स्थापयामि अग्निर्मूर्धा देवाः काकतपतेः पृथिव्या अयम् अपागुरेतागुषि जिन्वते ओम भूर्भुवः स्वः भौमाय नमः ओममाह्यामि स्थापयामि उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वामिष्टापूर्ते सग्गो सृजेथामयञ्च अस्मिन् सदस्ते अद्युत्तरस्मिन् विश्वे देवास इह मादयन्तामो प्रतिष्ठा ओम भूर्भुवः स्वः बुधाय नमः बुद्धमाह्यामि स्थापयामि बृहस्पते अति अदर्जो अरेहाद्यो मद्विभातिक्रतो मज्जने खू यदि दयच्छवसरेत प्रजासु द्रविणं देहि चित्रम् ओम भूर्भुवः स्वः बृहस्पतये नमः बृहस्पतिमाह्यामि स्थापयामि अन्नात् परिश्रुतो रसं ब्रह्मणा व्यपिबच्छत्रं पयाः सोमं प्रजापतिः एतेन सद्यमिन्द्रियं विपानगो शुक्रमन्धस इन्द्रस्यमिदं पयोमृतं मधु ओम भूर्भुवः स्वः शुक्राय नमः शुक्रमाह्यामि स्थापयामि सन्नो देवीरभिष्टाय आपो भवन्तु भीताये संजोरविस्रवन्तु नः ओम भूर्भुवः स्वः शनिश्चराय नमः शनिश्चरमाह्यामि स्थापयामि गयानश्चित्र आभुवदूते सदा वृदः सखा गया सचिष्ठया वृथा ओम भूर्भुवः स्वः राहवे नमः राहुमाह्यामि स्थापयामि केतुं कृण्वन्नगेतवे पेशो मर्या अपेशसे समुखद्विरजायथा ओम भूर्भुवः स्वः केतवे नमः केतुमाह्यामि स्थापयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताता भूर्भुवः स्वः ईश्वराय नमः ईश्वरमाह्यामि स्थापयामि ईशते लक्ष्मीस्तपत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यात्तं निखाडामुम्म इखाडा सर्वलोकं इखाडा ओम भूर्भुवः स्वः उमायै नमः उमामाह्यामि स्थापयामि यदक्रन्दाः प्रथमं जायमान् समुद्रादुतवा पुरे खाता सेनस्य वक्षा हरिणस्य बाहु उपस्तुत्यं महि जातन्त अरवन्ना ओम भूर्भुवः स्वः स्कन्दाय नमः स्कन्दमाह्यामि स्थापयामि विष्णोराराटमसि विष्णोः स्नप्त्रेस्तो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैश्रवमसि विष्णवे त्वा ओम भूर्भुवः स्वः विष्णवे नमः विष्णुमाह्यामि स्थापयामि ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसे जायता महाराष्ट्रे राजन्यासुरैकव्यो दिव्याधिमहारथो ध्यायतां दोग्धृधनुर्वोढा नड्वानासु सप्ति पुरन्धिर्योगा जिष्णो रथिष्ठाः सवेयो युवास्य यजमानस्य वीरो
જાયતા નિકામે નિકામે નઃ પર્જન્ય વરે ખલુ બલવદયો ન ઓખદય પર્યંતાંજો કક્ષેમો નઃ કલ્પતામ ભૂર્ભુવસ્વ બ્રહ્મણે નમઃ બ્રહ્મણમ આહ્યામિ સ્થાપયામિ સજોગા ઇન્દ્ર સગણો મરુદ્ભે સોમમ પીબવૃત્રઃ શૂરવિદ્વાન્ના જહિ સદરુરપમૃદો નો દસવાધા ભયંક્રેણો હિ વિદ્વદોનઃ ભૂર્ભુવસ્વ ઇન્દ્રાય નમઃ ઇન્દ્રમાહ્યામિ સ્થાપયામિ ધમાય તવાંગીરસવાતે પિતૃમતે સ્વાહા સ્વાહા ધર્માય સ્વાહા ધર્મવિદરે ભૂર્ભુવસ્વ યમાય નમઃ યમાહ્યામિ સ્થાપયામિ હારે ખીરસી સમુદ્રસ્વત્યાથિત્યા ઉન્નયામિ સમાપો અલ્વીરગમદ સમો ખાદિવીરો ખાદિ ભૂર્ભુવસ્વ કાલાય નમઃ કાલમાપયામિ સ્થાપયામિ ચિત્રાવસો સ્વસ્તિ દેવારમદેયા ભૂર્ભુવસ્વ ચિત્રગુપ્તાય નમઃ ચિત્રગુપ્તમાહ્યામિ સ્થાપયામિ અગ્નિન્દોતાંબુરો દધે હવ્યવાહમુપબ્રુવે ઓમ ભૂર્ભુવસ્વ અગ્નયે નમઃ અગ્નિમ આહ્યામિ સ્થાપયામિ આપો હિષ્ટામયો ભુવસ્તાન ઊર્જે દધાતના મહેરણાય ચક્ષસે ભૂર્ભુવસ્વ અદભ્યો નમઃ અદભ્યોમ આહ્યામિ સ્થાપયામિ યોના પૃથિવીનો ભવાનક્ષરા નિવેશને ગચ્છાનઃ સારમસપ્રેથાઃ ઓમ ભૂર્ભુવસ્વ ધરાય નમઃ આહ્યામિ સ્થાપયામિ ઇદં વિષ્ણોર્વિચક્રામે ત્રેધાની દધે પદમ સમૂઢમસ્ય ભાગો સુરે સ્વાહા ઓમ ભૂર્ભુવસ્વ નારાયણાય નમઃ નારાયણમ આહ્વયામિ સ્થાપયામિ તારમિન્દ્રમવિતારમિન્દ્રગો હવે હવે સુહવગો સુરમિન્દ્રમ્મા વહ્યામિ સક્રમ ભૂરમિન્દ્રગો સ્વસ્તિ નો મઘવા દાદવીન્દ્રા ભૂર્ભુવસ્વ ઇન્દ્રાય નમઃ ઇન્દ્રમાહ્યામિ સ્થાપયામિ આદિત્યેરાસનાસીન્દ્રાણ્યા ઉષ્ણીઘાઃ ઓઘાસે ઘર્માય દિગવા ઓમ ભૂર્ભુવસ્વ ઇન્દ્રાણ્યે નમઃ ઇન્દ્રાણીમાહ્યામિ સ્થાપયામિ પ્રજાપતે નત્વદેતાન્યન્યો વિશ્વરૂપા નિપરિતા બભૂવ જતકામાસ્તે જોમસ્તન્નો અસ્તુ ભાય કોશ્યામપદાયો રયિણામ ભૂર્ભુવસ્વ પ્રજાપતये નમઃ પ્રજાપતિમાહ્યામિ સ્થાપયામિ નમોસ્તુ સર્વેભ્યો જે કે ચ પૃથિવી મનો જે અંતરિક્ષે જે દિવી તેભ્યઃ સર્વેભ્યો નમઃ ઓમ ભૂર્ભુવસ્વ સર્પરાજાય નમઃ સર્પરાજમ આહ્વયામિ સ્થાપયામિ જગનાનમ પ્રથમં પુરસ્તાદ્વિષીમતઃ સુરુચો
वेन आवाहा सबुदिन्या उपमा अस्य विष्ठाः सतश्च योनिवसतश्च विवाह ॐ भूर्भुवः स्वः ब्रह्मणे नमः ब्रह्मणम् आह्वयामि स्थापयामि गणानन्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधिनान्त्वा निधिपतिगुं हवामहे भजो मम अहमजानि गर्भधमात्वमजासि गर्भधम् ॐ भूर्भुवः स्वगं गणपतये नमः गणपतिमाह्वयामि स्थापयामि अम्बे अम्बिकें बालिके न मानयति कश्चन सस्त्य स्वकः सुभद्रिकाङ्गं पेलवासिनीम् ॐ भूर्भुवः स्वः दुर्गायै नमः दुर्गाम् आह्वयामि स्थापयामि आतो वा मनो वा गन्धर्वा सप्तविज्ञो सतिः ते अग्रे स्तमयं जसे अस्मिन् जवमादधुः ॐ भूर्भुवः स्वः वायवे नमः वायुम् आह्वयामि स्थापयामि घृतं घृतपावानाः पिबत वसं वसा पावानाः पिबत तरिक्षस्य हविरसि स्वाहा दिशा प्रदिश आदिश भेदिश उद्दिश दिग्भ्याः स्वाहा ॐ भूर्भुवः स्वः आकाशाय नमः आकाशम् आह्वयामि स्थापयामि वाङ्कसा मधुमत्वसेनासो नृतावते जगनाम् मे क्षदाम ॐ भूर्भुवः स्वः अश्विनीभ्यां नमः आह्वयामि स्थापयामि वास्तोक्पते प्रतिजानी यस्वान् स्वावेशो अनमीवो भवानः जगवे महे प्रतिदन्नो युगस्वसन्नो भवद्विपदे सञ्जतुपदे भूर्भुवः स्वः वास्तुपुरुषाय नमः वास्तुपुरुषम् आह्वयामि स्थापयामि हि स्पशमविधान्यन्यमस्मात् वैश्वानरा पुर एतारमग्नेः मे नम वृधन्नमृता अमर्यं वैश्वानरं क्षेत्रजित्याय देवाः भूर्भुवः स्वः क्षेत्राधिपतये नमः क्षेत्राधिपतिम् आह्वयामि स्थापयामि त्रातारमिन्द्रमवितारमिन्द्रज्ञो हवे हवे सुहवज्ञो सूरमिन्द्रम् मह्यामि सकं भूर्गमिन्द्रगो स्वस्ति नो मघवाधात्वेन्द्रः भूर्भुवः स्व इन्द्राय नमः इन्द्रम् आह्वयामि स्थापयामि वन्नो अग्ने तव देवपायुभिर्मघो नो रक्षतन्वस्तभञ्जा तातो गद्यतनये गवामस्य निमे खग्गो रक्षमाणस्तव भ्रते ॐ भूर्भुवः स्व अग्नये नमः अग्निमाह्वयामि स्थापयामि ब्रह्माय तवाङ्गिरसवते पितृमते स्वाहा स्वाहा धर्माय स्वाहा धर्मः वितरे भूर्भुवः स्व यम धर्माय नमः यम धर्ममाह्वयामि स्थापयामि सुन्वन्त यजमानमिच्छस्ते
मन्वितस्करस्य अन्यमस्मदिच्छा साधा साधया नमो देवे निरितुभ्यमस्तु ॐ भूर्भुवस्व निरुतये नमः वयं स्थापयामि तत्वाजामि ब्रह्मणा वन्दमानस्तदासास्ते यजमानो हविर्भिः अहेडमानो वरुणे हवद्युरुसको समा न आयो प्रमुखी ॐ भूर्भुवस्व पश्चिमाधिपति वरुणाय नमः वरुणमाह्वयामि स्थापयामि हातो वा मनो वा गन्धर्वा सप्तविज्ञो सते अग्रे स्वमयां जांसे अस्मिन् जवमाददो ॐ भूर्भुवस्व सर्वव्यापक प्राणदात्रे वायवे नमः वायुवाहवयामि स्थापयामि यज्ञो सोमभ्रते तव मनस्तनो खुविभ्रताः प्रजावन्दः सचे महि भूर्भुवस्व धनभण्डारी कुबेराय नमः कुलदेवता श्रीलक्ष्मी जदृति मेघा स्वाहा प्रज्ञा सरस्वती पूर्वाश्वास गणेश गौर्यादि मातृभ्यो नमः उत्तर भोजनार्थे नमस्कार समर्पयामि पुष्परा के वर्धिनी कलश भगवान નું સ્મરણ કરજો પાંચ નદિયા સરસ્વતી માપે આંજે સસ્રોતસા सरस्वती तो पांचधासो देशे भवसरिता વર્ધિની કલશ મંડલ દેવતાભ્યો નમઃ ઉત્તર પૂજનાર્થે ગંધાક્ષર પુષ્પાણિ समर्पयामि હાથ જોડીને પ્રાર્થના કરજો નમામિ ગંગે તવ પાદ પંકજાં સુરાસુરૈર્વા